दुर्गा जीके जे 100 नाम छै ओ सुनू। श्री दुर्गा अष्टोत्तर सतनाम स्तोत्रम सुनू। सतनाम प्रयच्छामि विष्णु कमलाननेन यश प्रसाद मात्रेण दुर्गा प्रीता भविष्यति। ओम सती साध्वी भवप्रीता भवानी भवमोचनी आर्जा दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा महातपा मनोबुद्धिरङ्कारा चित्तरूपा चिताचिति सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भाविनी भाव्या भाव्या भव्या सदागति शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पट्टाम्बरपरिधाना कलम जिञ्जरञ्जिनी अमय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मातङ्गमणिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा च वाराही लक्ष्मी स पुरुषाकृति विमलोत्कृष्णी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुम्भ शुम्भ हननी महिषासुरमर्दिनी मधुकैटभन्त्री च चण्डमुण्ड विनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेक शस्त्रहस्ता च अनेका शस्त्रस्य धारिणी कुमारी च कन्या च कैशोरी युवती यति अप्रौढ़ा च प्रौढ़ा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नाशद्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायं हैन हस्तिनमेव च चतुर्वर्ग तथा चान्ते लभेन् मुक्ति च शाश्वती। कुमारी पूज्ययित्वा तु ध्यात्वा देवी सुरेश्वरी पूजयेत परया भक्त्या पठे नाम शताष्टकम् तस्य सिद्धिर्भवे देवी सर्वैः राजानोदास्तां यान्ति राजश्रियमवाप्नुयात्। गोरोचनालक्तकुङ्कुमेन सिन्दूरकपूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धार्यते पुरारी। भौमावास्या निशामग्रे चन्द्रे शतभिकाङ्गते विलिख्य प्रपठेत् स्तोत्रं च स भवेत् सम्पदाप्रदम्। इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनाम स्तोत्रं समाप्तम्। जय माँ भवानी, जय माँ दुर्गा। हे मैया सबके रक्षा करो।